ओ योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्ताम् सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो माम् ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः प्रातस्मरणीयाः एतस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्री सोमनाथचरणाः भगवन्तः पुराणपुरुषोत्तमाः अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः सद्ग्रन्थपरायणाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य परमया करुणया विभोर्वात्सल्येन च अद्य पुनरेकवारमस्माभिः परमपावनेऽस्मिन् श्रावणमासे कृष्णपक्षे त्रयोदश्यां भौमवासरे एतदनुसारं सेप्टेम्बर् मासस्य 12 दिनाङ्के 23-उत्तर-2000तमे वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां श्रीमच्छङ्कराचार्याणां वाणीं गातुं श्रोतुं च अवसरः सम्प्राप्तः। इदमस्ति अस्माकं समेषां परमं सौभाग्यम्। अत्रावसरे भवत्सुविराजमानं परमात्मानं नत्वा भवतां सर्वेषां स्वागतं च कृत्वा पुनरेकवारं मङ्गलाचरणपूर्वकम् एतस्य मङ्गलग्रन्थस्य वयं यात्रां कुर्मः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। आत्मा पञ्चकोशविलक्षणः इत्यस्य विषयस्य चर्चा चलति। चर्चायामस्यां कः आत्मा पञ्चकोशेभ्यः भिन्नः अयमात्मा कैः विशेषणैः युक्तः तर्हि अस्माभिः ज्ञातं यत्र स्वयं प्रकाशः अस्ति आत्मा स्वयं प्रकाशितः वर्तते। आत्मना सर्वं प्रकाशितं भवति, आत्मानं प्रकाशयितुं न कोऽपि समर्थः। आत्मा स्वयं प्रकाशितः अस्ति। यथा यदादित्यगतं तेजो जगद्भासयतेऽखिलम् यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् तर्हि परमात्मना प्रदत्तं तत्तेजः वर्तते। यत्तेजः आदित्ये अस्ति, यत्तेजः चन्द्रमसि अस्ति, यत्तेजः अग्नौ अस्ति। तद्वत् अस्माकं मुखे यः प्रकाशः अस्ति, अस्माकं वाण्यां यः प्रकाशः अस्ति, स च प्रकाशः न तु मुखस्य वर्तते। नेत्रयोः यत् प्रकाशः अस्ति, यः प्रकाशः अस्ति, स च प्रकाशः अपि न तु नेत्रयोः वर्तते, अपितु आत्मनः प्रकाशः अस्ति। आत्मना इदं शरीरं प्रकाशितं प्रतीयते, न केवलं प्रतीयते अपितु अस्ति।
यावत् काल पर्यन्तं शरीरे आत्मा अस्ति तावत् काल पर्यन्तं शरीरस्य शोभा, शरीरस्य कान्ति, शरीरस्य भव्यता, शरीरस्य दिव्यता भिन्ना भवति। किन्तु यदा एकवारम् एतस्मात् शरीरात् आत्मा निर्गच्छति पश्चात् एतस्य शरीरस्य किं रूपं, का स्थितिः तद् अस्माभिः कदाचित् विलोकितं स्यात् अन्यस्य कस्यचित् मरणावसरे। कथनस्य इदं बीजं हस्तः कार्यं करोति वा हस्ताभ्यां कार्यं भवति, पद्भ्यां गमनं भवति, याः क्रियाः भवन्ति, यद् ज्ञानम् अस्माभिः समर्ज्यते एतत् सर्वम् आत्मनः कृपाप्रसादेन भवति। एतादृशस्य शुद्धात्मतत्त्वस्य अत्र चर्चा चलति। तर्हि अयं पञ्चकोशविलक्षणः अस्ति, अयं स्वयं ज्योतिः अस्ति, तिसॄणाम् अवस्थानाम् अयं साक्षी अस्ति, एवं च निर्विकारः, निरञ्जनः, सदानन्दः अस्ति इति आत्मनः विशेषणानि अस्माभिः ज्ञातानि। अस्माकं शरीरे समये समये परिवर्तनं दृश्यते, कारणं शरीरस्य षड्भावविकाराः सन्ति। अस्ति, जायते, वर्धते, विपरिणमते, अपक्षीयते, विनश्यति इति षड्भावविकाराः सन्ति। षड्भावविकाराः नाम किम्? तर्हि समये समये शरीरे यत् परिवर्तनम् अवलोक्यते तस्य परिवर्तनस्य कारणम्। तत्र षट् क्रियाः सन्ति। अस्ति इति एका क्रिया, मातुः गर्भे यदा इदं शरीरं भवति, पश्चात् जायते इति जातकर्म संस्कारः, पश्चात् वर्धते, शनैः शनैः शिशुवस्थायाः आरभ्य वृद्धावस्थां यावत् शरीरस्य या वृद्धिः भवति, वर्धते, विपरिणमते अर्थात् अत्र समये समये परिवर्तनम् आगच्छति, विपरिणमते, अपक्षीयते पश्चात् कालक्रमेण एतत् शरीरं पुनः शीर्णतां प्राप्नोति। शीर्यते यत्तत् शरीरमिति शरीरस्य व्याख्या कृता वर्तते। बाल्यावस्थायां शनैः शनैः सर्वं वर्धमानं भवति, किन्तु वृद्धावस्था यदा निकटे आगच्छति, वृद्धावस्था न प्रतिदिनम् अस्माकं शरीरस्य या यात्रा वर्तते सा मृत्युं प्रति अस्ति। तर्हि विपरिणमते, अपक्षीयते पश्चात् तत्र क्षयः भवति। शनैः शनैः दन्तानां क्षयः, केशानां क्षयः, नेत्रयोः द्रष्टुं या शक्तिः अस्ति तस्याः शक्तेः क्षयः, कर्णयोः श्रोतुं या शक्तिः अस्ति तस्याः शक्तेः क्षयः, चरणयोः चलितुं या शक्तिः अस्ति तस्याः शक्तेः क्षयः। एवं प्रकारेण शनैः शनैः यः क्षयः भवति इति अपक्षीयते। पश्चात् विनश्यति, एतस्य शरीरस्य नाशः भवति यदा मृत्युः परमात्मना निर्धारितः वर्तते तदा। पंचमी लिखिता धात्रा षष्ठिर्नैव भविष्यति, यस्य मृत्युः दिने यस्मिन् तस्मिन् दिने भविष्यति। तर्हि विनश्यति इति। तर्हि षड्भावविकारात्मकम् इदं शरीरं वर्तते। शरीरे समये समये यत् परिवर्तनम् आगच्छति तत् परिवर्तनस्य कारणमपि आत्मा अस्ति। मनसः परिवर्तनम् अस्ति। बाल्यावस्थायाम् अस्माकं मनः यादृशं भवति, युवावस्थायां मनः यादृशं भवति, प्रौढावस्थायां वा वृद्धावस्थायां मनसः या स्थितिः भवति, तासु सर्वासु स्थितिषु अपि परिवर्तनम् अस्माभिः अवलोक्यते। अस्माभिः स्वयं विचारः क्रियते यत् पूर्वं मम मनः कीदृशम् आसीत्, वर्तमाने मम मनः कीदृशम् अस्ति, भविष्यत्काले मम मनः कीदृशं भविष्यति इति विचारः यदि अस्माभिः क्रियते चेत् भूतकालस्य वर्तमानकालस्य च प्रमाणेन अत्र द्रष्टुं शक्यते यद् मया समये समये मनसि अपि परिवर्तनं विलोकितम् अस्ति, बुद्ध्यामपि परिवर्तनम् अस्ति। बाल्यावस्थायां यादृशी बुद्धिः भवति तर्हि क्रीडां कर्तुं क्रीडनकानि साधनानि यथा अपेक्षितानि सन्ति, पश्चात् यदा शिशु अवस्थां त्यक्त्वा कुमारावस्थां युवावस्थां प्राप्नुमः, अस्माकं बुद्ध्यामपि विचारपरिवर्तनं काले काले अस्माभिः दृष्टं वर्तते।
कथनस्य इदं बीजमस्ति यत् शरीरे यत् परिवर्तनम् आगच्छति, मनसि यत् परिवर्तनम् आगच्छति, बुद्ध्यां यत् परिवर्तनम् आगच्छति, एतेषां सर्वेषां परिवर्तनानां कारणम् आत्मा अस्ति, किन्तु तस्मिन् आत्मनि कदापि परिवर्तनं नागच्छति। बाल्यावस्थायां यः आत्मा आसीत्, युवावस्थायामपि सैव आत्मा भवति, तत्र परिवर्तनं नास्ति। बाल्यावस्थायाम् आत्मनः या स्थितिः, या अवस्था, या भूमिका आसीत्, सा एव स्थितिः, सा एव अवस्था, सैव भूमिका युवावस्थायां भवति। इयमेव भूमिका पुनः वृद्धावस्थायां भवति। अर्थात् अपरिवर्तनशीलः यः अस्ति सः आत्मा अस्ति, अन्यत् सर्वं परिवर्तनशीलम् अस्ति। अस्माभिः उच्यते यत् संसारस्य नियमः अस्ति, यत् समये समये तत्र परिवर्तनम् आगच्छति। परिवर्तनमिति संसारस्य नियमः इति वाक्यं सुप्रसिद्धम् अस्ति, किन्तु परिवर्तनस्य नियमः संसाराय अस्ति, न तु आत्मने। एकमेव स्थानं तादृशम् अस्ति, एकमेव तत्त्वं तादृशम् अस्ति, यस्मिन् तत्त्वे कदापि परिवर्तनं नागच्छति। तत् तत्त्वं नाम आत्मतत्त्वम्। एतादृशस्य आत्मतत्त्वस्य अत्र चर्चा भवति। अर्थात् आत्मा अपरिवर्तनशीलः अस्ति। कारणं जगति वा शरीरे यत् प्रकाशमयं जगत् अनुभूयते, अवलोक्यते, तस्य श्रेयः वर्तते आत्मने। तस्य श्रेयः अस्ति आत्मने। तर्हि आत्मना सर्वं प्रकाशितमस्ति, आत्मनि परिवर्तनं न भवति। आत्मने प्रकाशं दातुं न कोऽपि समर्थः। आत्मा स्वयं प्रकाशितः, स्वयं ज्योतिः इति बहु महत्वपूर्णं विशेषणं वर्तते आत्मनः। अवस्थात्रय साक्षी, पंचकोशातीतः, सच्चिदानन्दस्वरूपः, यानि विशेषणानि सन्ति आत्मनः, तानि सर्वाण्यपि विशेषणानि बहु महत्वपूर्णानि सन्ति। चतुर्भिः शब्दैः आत्मनः स्वरूपं ज्ञातुं शक्यते। त्रिभिः शरीरैः भिन्नः। शरीरं त्रिविधमस्ति, स्थूलं शरीरं, सूक्ष्म शरीरं, कारण शरीरम्। एतैः शरीरैः वा एतेभ्यः शरीरेभ्यः अयम् आत्मा भिन्नः। तिसॄणाम् अवस्थानां साक्षी अस्ति। जाग्रतावस्थायामपि आत्मनः सत्ता भवति, स्वप्नावस्थायामपि आत्मनः सत्ता भवति, निद्रावस्थायामपि आत्मनः सत्ता भवति। तर्हि कश्चित् तथा विचारयति, जाग्रतावस्थायामपि शरीरं भवति, जाग्रतावस्थायामपि मनः भवति, जाग्रतावस्थायामपि बुद्धिः भवति। तद्वत् स्वप्नावस्थायामपि शरीरं भवति, स्वप्नावस्थायामपि मनः भवति, स्वप्नावस्थायामपि बुद्धिः भवति। बुद्धिः अस्ति चेदेव स्वप्नः अस्माभिः विलोक्यते। किन्तु निद्रावस्थायां शरीरं भवति, किन्तु शरीरस्य सत्ता न भवति। निद्रावस्थायां मनः भवति, किन्तु मनसः सत्ता न भवति। निद्रावस्थायां बुद्धिः भवति, किन्तु बुद्ध्याः सत्ता न भवति। निद्रावस्थायां मनः कुत्र भवति? तर्हि निद्रावस्थायां मनः अस्माकं हृदि एका नाडी वर्तते, पुरितत् नाम्नी नाडी अस्ति। तस्यां नाड्यां मनः भवति। अतः मनसः अपि सत्ता नास्ति। मनः यदा तस्यां नाड्यां भवति पश्चात् कार्यं न करोति। आत्मा तु तदानीमपि कार्यरतः वर्तते। यदा वयं निद्रावस्थायां भवामः चेदपि आत्मनः सत्ता अस्ति। तर्हि अत्र कथनस्य इदं बीजं यत् अयम् आत्मा कदापि सत्वगुणेन, रजोगुणेन, तमोगुणेन च मलिनः न भवति। अयं गुणातीतः अस्ति। आत्मा गुणातीतः अस्ति। एकः परमात्मा एव गुणातीतः अस्ति इति न। परमात्मनि ये गुणाः सन्ति ते एव गुणाः आत्मनि अपि सन्ति। कारणम् अयं तस्यैव अंशः इति शास्त्रैः निम्निं घोषः कृतः वर्तते। आत्मा परमात्मनः अंशः अस्ति। तर्हि परमात्मा अंशी अस्ति, आत्मा तस्य अंशः अस्ति। तर्हि अंशी वा अंश्यां वा अंशौ ये गुणाः भवन्ति ते एव गुणाः अत्र
आत्मनि अपि भवन्ति। अंशिनी यद्यदस्ति तत्तत् सर्वमपि अंशे अपि अस्ति इति अत्र अस्माभिः ज्ञातम्। अर्थात् मनः विकारयुक्तमस्ति, बुद्धिः विकारयुक्ता अस्ति, शरीरं विकारयुक्तमस्ति, किन्तु आत्मा निर्विकारी अस्ति, तत्र विकारः नास्ति। सः शुद्धः बुद्धः स्वयं ज्योतः वा स्वयं ज्योतिः एवं प्रकारेण वर्तते। तर्हि विद्वांसः एवं च भगवत्पादानां ये शिष्याः सन्ति ते सर्वेपि शिष्याः एतस्यां चर्चायां वदन्ति यत् पञ्चकोशानां निषेधः क्रियते, पश्चात् यद् अवशिष्यते तद् किमस्ति? आत्मतत्त्वस्य किं स्वरूपम् इति चर्चायाम् अत्र भगवत्पादाः स्वशिष्यैः सह संवादं कुर्वाणाः सन्ति, संवादरताः सन्ति। विचारयन्तु केवलम् एकवारं यद् केदारधाम्नि कुत्रचित् कस्मिंश्चित् पवित्रे स्थाने प्रकृत्यां गंगायाः तटे एकः भगवत्पादः कुत्रचित् उच्चासने स्थितः वर्तते, एवं च सन्मुखे तस्य चत्वारः शिष्याः स्थिताः सन्ति, एवं च एतादृशी चर्चा चलति, या चर्चा पारमार्थिकी वर्तते। पारमार्थिकी चर्चा नाम संवादः, पारमार्थिकी चर्चा नाम अध्यात्म तत्त्वम्। तर्हि एतादृशस्य अध्यात्म तत्त्वस्य चर्चायां भगवत्पादाः स्वयं वदन्ति, एवं च तेषां शिष्याः शृण्वन्ति। कीदृशी सा अवस्था स्यात्, कीदृशी सा स्थितिः स्यात्, कल्पनायाः विषयः, किन्तु विचारपूर्णोऽयं प्रसङ्गः वर्तते। अस्माभिस्तु पश्यन्त्या वाण्या तदवलोकयितुं शक्यते, कल्पनां कर्तुं शक्यते यत् कीदृशं तद् वातावरणं स्यात् यत्र एकः भगवत्पादः उपविष्टः, चत्वारः तस्य शिष्याः स्थिताः, एवं च विवेकचूडामणि विषये ते चर्चां कुर्वन्ति, मध्ये मध्ये प्रश्नान् अपि कुर्वन्ति शिष्याः। यथा अग्रे शिष्य उवाच इति आगच्छति, अर्थात् तेषु शिष्येषु कश्चिदेकः शिष्यः प्रतिनिधिरूपेण वदति, यथा शौनकादि ऋषीणां प्रतिनिधिरूपेण कश्चिदेकः प्रबुद्धः कुलपतिः शौनकः वदति, तद्वत् अत्र एकः शिष्यः वदति। श्रीमद्भागवत महापुराणे यदा यदा सनत्कुमाराः वदन्ति तदा तदा कुमारा ऊचुः इति आगच्छति। प्रश्नः भवति कदाचित् मम मनसि, यत् कुमारा ऊचुः आगच्छति चेत् चत्वारः अपि कुमाराः सहैव वदन्ति, एवं च समानमेव वदन्ति इति एकः प्रश्नः भवति। अत्र चत्वारः शिष्याः पठनरताः सन्ति, किन्तु तेषु शिष्येषु कश्चिदेकः शिष्यः वदति। कारणम् उवाच इति अत्र क्रियापदं वर्तते। उवाच ऊचु, ऊचतुः ऊचुः, एवं प्रकारेण लिट्लकारस्य इमानि रूपाणि भवन्ति। तर्हि शिष्य उवाच, तेषु शिष्येषु कश्चिदेकः शिष्यः वदति, मिथ्यात्वेन निषिद्धेषु कोशेष्वेतेषु पञ्चसु सर्वाभावं विना किञ्चिन्न पश्याम्यत्र हे गुरो, विज्ञेयं किमु वस्त्वस्ति स्वात्मनात्मविपश्चिता। एवं प्रकारेण सार्धैकश्लोकः वर्तते। अत्र पृच्छति, जिज्ञासा अस्ति, पञ्चकोशानां निषेधः कृतः, तर्हि इदानीम् एकः प्रश्नः, कदाचित् अस्मासु अपि एतस्य प्रश्नस्य प्रादुर्भावः भवति, उदयः भवति चेत् वरम्, किन्तु अस्माकमपि जिज्ञासां निराकर्तुं कश्चिदेकः शिष्यः पृष्टवान्। आदौ पदच्छेदः, मिथ्यात्वेन निषिद्धेषु कोशेषु एतेषु पञ्चसु सर्व अभावं विना किञ्चित् न पश्यामि अत्र हे गुरो, विज्ञेयं किम् उ वस्तु अस्ति स्वात्मना आत्मविपश्चिता इति पदच्छेदः। सावधानेन श्रोतव्यम्। भवतु
कदाचित् सर्वेषामपि श्लोकानां ज्ञानं न भवति, किन्तु मध्ये मध्ये कश्चित् प्रश्नं करोति चेत् अस्माभिः प्रश्ने ध्यानं देयम्। यत् कीदृशोऽयं प्रश्नः, मम मनसि किमर्थम् एतस्य प्रश्नस्य आविर्भावः न जातः, समुत्पन्नः न जातः। तर्हि अत्र प्रश्नः अस्ति सामान्यतया, हे गुरो, यदि पंचकोशेभ्यः आत्मा भिन्नः अस्ति, यदि पंचकोशानां निषेधः क्रियते, तर्हि एकं शून्यम् एव अवशिष्यते, अन्यत् किमपि अवशिष्टं न भवति, किमपि नावलोक्यते। तर्हि बुद्धिमान् मनुष्यः कया रीत्या अनेन शून्येन सह तादात्म्यं साधयितुं शक्नोति? भवन्तः जानन्ति एव, तथापि अहं पुष्टिं करोमि। भगवत्पादैः यदा अयं विषयः चर्चितः निष्कासितः, तस्मिन् समये बौद्धानां बहु साम्राज्यम् आसीत्। बौद्ध धर्मस्य तस्मिन् समये ख्यातिः आसीत्। अस्माकम् अवतारवादे बुद्धः इति एकः अवतारः अस्ति। शास्त्रेभ्यः सिद्धान्तेभ्यः अवतारेभ्यः अयं बुद्धः भिन्नः अस्ति इति न, किन्तु बौद्धानाम् एकः वादः अस्ति, शून्यवादः। एतस्य शून्यवादस्य तात्पर्यं किमस्ति, समाधानं किमस्ति, तत् प्रतिपादयितुं भगवत्पादः इमां चर्चां करोति, एतत् चर्चयति। शिष्यः अपि जानाति, यः सम्यक् प्रकारेण स्वगुरुं जानाति, पुनश्च स्वीकरोति, तदैव चिन्तयति, स एव शिष्यः अस्ति इति कृत्वा भगवत्पादैः एव कदाचित् प्रेरणा प्रदत्ता स्यात्, यदयम् एतस्मिन् सन्दर्भे किमपि वदेत्, किमपि पृच्छेत्। तेषु शिष्येषु अन्यतमः कश्चिदेकः पृच्छति, यदा पंचकोशानां निषेधः विधीयते, पश्चात् तु एकमेव तत्त्वम् अवशिष्यते, शून्यं तत्त्वं, किमपि नावशिष्यते। इन्द्रियाणां निषेधः कृतः, अन्तःकरणस्य निषेधः कृतः, कर्मेन्द्रियाणां, ज्ञानेन्द्रियाणां, पंचतन्मात्राणां, पंचकोशानां, शनैः शनैः सर्वेषां निषेधः कृतः। पश्चात् आत्मतत्व विषये चर्चा कर्तव्या अस्ति चेत् एकं शून्यमेव अन्ते प्रतीयते। पश्चात् कस्मिन् विषये विचारः कर्तव्यः? तर्हि एते पंचकोशाः मिथ्याः सन्ति। एतद् भवद्भिः सिद्धं विहितं, सिद्धं कृतं। पंचकोशाः मिथ्याः सन्ति। पश्चात् तु किमपि नावशिष्यते। किम् अवशिष्यते? अन्नमयकोशः अस्माभिः व्यतिरिक्तः, निषेधः कृतः। तद्वत् प्राणमयकोशस्य, तद्वत् मनोमयकोशस्य, तद्वत् विज्ञानमयकोशस्य, तद्वत् आनन्दमयकोशस्यापि यदा निषेधः कृतः, तर्हि पश्चात् किम् अवशिष्यते? निर्वाणषट्के तु एकेनैव शब्देन भगवत्पादेन निषेधः कृतः, न वा पञ्चकोशः। पंचकोशोऽपि अहं नास्मि। तर्हि शून्यम् अवशिष्यते। आध्यात्मिक तत्त्वस्य यदि विचारः बुद्ध्या भवति चेत् तत्र नैराश्यम् आगच्छति। सावधानेन श्रोतव्यम्। अध्यात्म तत्त्वम् इति एकं तादृशं तत्त्वं यस्य तत्त्वस्य चर्चा कदापि बुद्ध्या न भवति। अध्यात्म मार्गे बुद्धिः प्रवृत्ता भवति चेत् नैराश्यमेव आगच्छति। एवं च तर्काः समुत्पन्नाः भवन्ति। बुद्ध्याः एकं कार्यमस्ति, तर्कः। सा बुद्धिः यदा मनसा सह संलग्ना भवति पूर्णतया, तदानीं चेतसि मनसि तर्काणाम् आविर्भावः भवति।
अध्यात्म मार्गः एकः तादृशः मार्गः अस्ति यस्मिन् मार्गे न बुद्ध्याः आवश्यकता अस्ति न मनसः आवश्यकता अस्ति। हृदयेन आत्मना तत्र प्रवेशः प्राप्तव्यः भवति। तर्हि बौद्धानाम् एकः वादः अस्ति शून्यवादः। सर्वेषां निषेधे सति यद् अवशिष्यते तत् शून्यमस्ति। एवं च यदि एतत् शून्यमेव परमं सत्यमस्ति तर्हि अन्तिम सत्यरूपेण किम् एतस्य शून्यस्यैव स्वीकारः कर्तव्यः इति प्रश्नः। अत्र शून्य शब्दः प्रयुक्तः वर्तते। शून्य शब्दः प्रयुक्तः नाम श्लोके सर्वाभावं सर्वेषाम् अभावः। यदा सर्वेषाम् अभावः पश्चात् तु किमपि न पश्यामि हे गुरो, पश्चात् तु अहं किमपि न पश्यामि। कारणं मिथ्यात्वेन निषिद्धेषु कोशेषु एतेषु पंचसु कोशेषु एतेषु पंचसु कोशेषु निषिद्धेषु निषेधे सति किम् अवशिष्यते? विज्ञेयं किमु वस्त्वस्ति स्वात्मनात्मविपश्चिता। बुद्धिमान् मनुष्यः किं करोति? शून्य विषये विचारयति। तर्हि शून्यस्य विचारः कर्तव्यः। पुनश्च विचारः आगच्छति चेत् तत्र बुद्धिः आगच्छति। अध्यात्म मार्गे प्रवृत्तिः महापुरुषाणाम् एकं चिन्तनं वर्तते। विशेषतया श्रीमद्भागवत महापुराणस्य सन्दर्भे किं चिन्तनमस्ति, किं कथनमस्ति? अस्माकं षड् आस्तिक दर्शनानि सन्ति। तेषु षड् आस्तिक दर्शनेषु न्याय दर्शनस्य वैशेषिक दर्शनस्य या यात्रा वर्तते तया यात्रया कदापि श्रीमद्भागवत महापुराणस्य दर्शनं न कर्तव्यं। भवतु न्याय दर्शनमस्ति, वैशेषिक दर्शनमस्ति, किन्तु आभ्यां द्वाभ्यां दर्शनाभ्यां कदापि भागवत महापुराणस्य अध्ययनं न कर्तव्यम्। अन्यानि यानि दर्शनानि सन्ति नाम सांख्य दर्शनं, योग दर्शनं, मीमांसा दर्शनं, वेदांत दर्शनम् इति चत्वारि आस्तिक दर्शनानि अवशिष्टानि। पुनः तेभ्यः दर्शनेभ्यः वा तैः दर्शनैः एव कारणं श्रीमद्भागवत महापुराणं समाधि ग्रन्थः अस्ति। भगवता वेदव्यासेन भागवत महापुराणस्य रचनायै यदा प्रेरणा संप्राप्ता नारदात् तदा तर्कः न कृतः। न्याय दर्शनस्य विषयः अस्ति तर्कः, पुराणस्य विषयः अस्ति अर्कः। तत्र तु अर्कः वर्तते न तु तर्कः। वैशेषिक दर्शनस्यापि विषयः वर्तते तर्कः। अर्थात् मनः एवं च बुद्धिः इत्यनयोः द्वयोः साहचर्यं यदा यत्र भवति तत्र तर्कः समुपस्थितः भवति। कश्चिद् एकः जनः केनचिद् एकेन जनेन सह संपर्कं संघर्षं वा करोति चेत् चिन्ता नास्ति, किन्तु द्वयोः संघटनं भवति पश्चात् यद् भवति स च तर्कः अस्ति। तर्कः न कर्तव्यः। किन्तु अत्र एका जिज्ञासा स्थापिता शून्यवाद संदर्भे। बौद्धानां यः वादः अस्ति तस्मिन् संदर्भे एतस्य शून्यस्यैव उपनिषत्सु चर्चा कृता वर्तते पूर्ण शब्देन। पूर्णमदः पूर्णमिदम् इति अस्माभिः यदुच्यते उपनिषद् मन्त्रः अस्ति, किन्तु तत्र पूर्णमदः पूर्णं यदस्ति तत् पूर्णं नाम शून्यम्। तर्हि एतेषु पंचसु कोशेषु निषिद्धेषु यद् अवशिष्यते तत्तु शून्यमस्ति। तर्हि एतस्य शून्यस्य विचार संदर्भे भवान् किं कथयति? कारणं गुरुणा भगवत्पादेन यस्य यस्य निषेधः कृतः तस्य तस्य निषेधान्ते यद् एकम् अवशिष्यते तेषु अवशिष्ट पदार्थेषु एकं शून्यमेव अवशिष्टमस्ति इति अत्र कश्चित् एकः शिष्यः पृच्छति। तर्हि किं तत् शून्यं ज्ञेयमस्ति? एतस्य प्रश्नस्य यत् समाधानम् अस्ति तद् आदौ एव अहं
बहु संक्षेपेण तत् कथयामि। तस्य शून्यस्य पृष्ठे यदस्ति तस्य चिन्तनं कर्तव्यमस्ति, सा अस्माकं यात्रा अस्ति इति भगवत्पादाः वर्णयिष्यन्ति। किन्तु अस्माभिः ध्यानं देयं, शून्यम् अस्ति, शून्यस्य पृष्ठे अपि किमपि अस्ति। अस्माभिः शून्यं लिख्यते, शून्यं, तर्हि शून्यं यत्र लिखितं तस्य शून्यस्य पृष्ठे अपि, कारणं यस्मिन् पृष्ठे शून्यम् अस्माभिः लिखितं तत्र शून्यस्य पृष्ठे अपि पृष्ठम् अस्ति। पृष्ठं यत्र लिखितं, यथा अहं भूमौ शून्यस्य मुद्रां लिखामि, तर्हि शून्यमिति लिखितं, किन्तु कुत्र लिखितं? भूम्यां लिखितं वा, कर्गजे लिखितं वा, पृष्ठे लिखितं वा, फलके लिखितं वा, भित्तिकायां लिखितं वा, हस्ते लिखितं चेत् तस्य शून्यस्य पृष्ठे अपि एकं तत्त्वम् अस्ति। तस्य तत्त्वस्य चर्चायां भगवत्पादाः सन्ति। अर्थात् शून्यमपि पूर्णं नास्ति, ततोप्यग्रे यात्रा वर्तते। अस्माभिः यत्र शून्यस्य कल्पना क्रियते, यथा अहं भित्तिकायां न लिखामि, यथा अहं पुस्तके न लिखामि, यथा अहं भूम्यां न लिखामि, यथा अहं हस्ते न लिखामि, एवमेव अहम् अत्र लिखामि, अत्र अहं शून्यं करोमि, तर्हि अत्र शून्यस्य पृष्ठे अपि आकाशतत्त्वम् अस्ति। एवं च शास्त्रेषु आकाशतत्त्वस्य कल्पना परमात्मना सह कृता वर्तते। कारणम् आकाशतत्त्वं यथा व्याप्तमस्ति तथा परमात्मतत्त्वं व्याप्तमस्ति। परमात्मनः तुलना आकाशतत्त्वेन सह कृता। एवं च एकः जीवः अस्ति। यः जीवः कुत्रचित् कदाचित् गृहस्य कोणे वसति। दत्तात्रेयस्य 24 गुरुषु अपि अयम् एकः गुरुः वर्तते। पृथिवी वायुराकाशमापोऽग्निश्चन्द्रमा रविः कपोतो जगरस्सिन्धु पतंगो मधुकृद्गजः मधुहा हरिणो मीनः पिङ्गला कुररोर्बक। एवं प्रकारेण तत्र 24 गुरूणाम् एका सूचिः तत्र प्रदत्ता वर्तते श्रीमद्भागवत महापुराणे 11 स्कन्धे। तर्हि शून्यस्य चर्चायामपि अस्माभिः न स्थातव्यं, ततोप्यग्रे काचित् यात्रा वर्तते। अहं यत्र शून्यं लिखामि तत्र पृष्ठे किमपि तत्त्वम् अस्ति, तस्य तत्त्वस्य चर्चायां भगवत्पादाः निपुणाः सन्ति। बहु सम्यक्तया शून्यवादस्यापि निराकरणं कृत्वा अग्रे गच्छन्ति। इति कृत्वा अग्रे आत्मस्वरूपं निरूपयितुं भगवत्पादाः सन्नद्धाः भवन्ति, सिद्धाः सन्ति। इदानीं ते वक्तुं प्रभवन्ति। किं कथयन्ति? श्री गुरुरुवाच। अत्र गुरुरुवाच नाम भगवान् शङ्करः वा भगवत्पादः वदति, शङ्कराचार्यः वदति, तत्तु अस्त्येव, किन्तु भगवत्पादानां शङ्कराचार्याणां पृष्ठे या एका गुरुशिष्य परम्परा वर्तते, तस्यां परम्परायां ये गुरवः समभवन् तेषु गुरुषु कश्चिदेकः गुरुः वदति। कथनस्य बीजं गुरोः कार्यमस्ति वक्तुं। गुरुः वदति, शिष्यः शृणोति। अत्र श्री गुरुरुवाच। विवेकचूडामणि ग्रन्थः भगवत्पादैः रचितः वर्तते। तर्हि अत्र मम दृष्ट्या श्री शङ्कराचार्य उवाच एतादृशं योजनीयं भवति, किन्तु तथा न प्रयुक्तम्। कारणं भगवत्पादाः कथयन्ति शून्यस्य पृष्ठे अपि किमपि तत्त्वमस्ति, तत् कथनमपि ममैव अस्ति इति न। मम ये गुरवः आसन्, तेषां ये गुरवः आसन्, तेषां ये गुरवः आसन्, अस्माकम् अयम् अति प्राचीनः सिद्धान्तः अस्ति इति कथनस्य बीजं। मम इदं कथनमस्ति इति न। इति कृत्वा श्री गुरुरुवाच अत्र स्थापितं स्यात् इति अहम् आकलयामि। कारणं शून्यस्य आकारः निश्चितः वर्तते। शून्यस्य आकारः निश्चितः अस्ति। तस्य आकारस्य पृष्ठे अपि किमपि तत्त्वमस्ति। तद् शून्यस्य आकारं निर्णेतुम् अवसरः अस्ति, किन्तु गुरोः यः आकारः अस्ति तस्य आकारस्य कल्पनां कर्तुं न शक्यते। इति कृत्वा शून्यस्य पृष्ठे कश्चित् गुरुः अस्ति, एवं च स च गुरुः एव तत्तत्त्वं ज्ञापयितुं बोधयितुं समर्थः अस्ति। इति कृत्वा अत्र भगवत्पादाः कथयन्ति श्री गुरुर्वाच इति। सत्यमुक्तं त्वया विद्वन् निपुणोऽसि विचारणे
अहमादि विकारास्ते तदभावोऽयमप्यनु सर्वे येनानुभूयन्ते यस्वयं नानुभूयते तमात्मानं वेदितारं विद्धि बुद्ध्या सुसूक्ष्मया। द्वाभ्यां श्लोकाभ्यां समर्थः गुरुः शून्यवादस्य समाधानं करोति वा समाधानं कर्तुं प्रवृत्तः भवति। आदौ पदच्छेदः सत्यम् उक्तं त्वया विद्वन् निपुणः असि विचारणे अहम् आदिविकाराः ते तद् अभावः अयम् अपि नु वा अनु सर्वे येन अनुभूयन्ते यः स्वयं न अनुभूयते तम् आत्मानं वेदितारं विद्धि बुद्ध्या सुसूक्ष्मया इति पदच्छेदः। सावधानेन श्रोतव्यम्। महत्वपूर्णः अयं विषयः। भवतु अस्माकं चेतसि प्रश्नः न समुत्पन्नः यत् सर्वेषामपि कोशाणां निषेधे सति यद् अवशिष्यते तत्तत्त्वमेव अत्र विचारणीयं तत्त्वमस्ति, तत्तत्त्वमेव लक्ष्यमस्ति, तत्तत्त्वमेव साध्यमस्ति, तत्रैव अस्माभिः स्थेयमस्ति, तत्रैव यात्रायाः परिसमाप्तिः भवति इति प्रश्नाः अस्माकं चेतसि न समुत्पन्नाः। भवतु, नास्ति कष्टं। किन्तु केनचित् एकेन प्रबुद्धेन छात्रेण शिष्येण प्रश्नः कृतः पश्चात् अस्माभिः विचारः कर्तव्यः, ओ एतादृशः प्रश्नः अत्र आवश्यकः आसीत्, भवतु मम मनसि प्रश्नः न जातः, किन्तु अनेन पृष्टः प्रश्नः महत्वपूर्णः अस्ति, इदानीं गुरुणा किम् उत्तरं दीयते तदहं सावधानेन शृणोमि इति जिज्ञासायाम् अस्माभिः सावधानेन श्रोतव्यम्। प्रथमे श्लोके अत्र द्वाभ्यां श्लोकाभ्यां यद् निरूपणं विहितं तत्र प्रथमः श्लोकः अस्ति। तत्र भगवत्पादः स्वशिष्यस्य यः प्रश्नः अस्ति तस्य प्रश्नस्य प्रशंसां करोति। इयं परम्परा वर्तते अस्माकं। प्रश्नस्य प्रशंसा आदौ एव। सत्यम् उक्तम् अर्थात् प्रश्नः योग्यः अस्ति। त्वया यदुक्तं त्वया सत्यम् उक्तम्। विद्वन् इति संबोधन एकवचनं वर्तते। विद्वान् शब्दः अस्ति। विद्वान् शब्दस्य रूपाणि यः जानाति सः विद्वान्। कारणं बहु क्लिष्टानि रूपाणि सन्ति। विद्वान्, विद्वांसौ, विद्वांसः, विद्वांसं, विद्वांसौ, विदुषः, एवं प्रकारेण रूपाणि भवन्ति। तर्हि तस्य संबोधन एकवचनं भवति विद्वन्। हे विद्वन्, त्वया यदुक्तं तत् सत्यमुक्तम्। अर्थात् प्रश्ने प्रश्नत्वम् अस्ति। निपुणः असि, त्वं प्रवीणः असि, विचक्षणः असि। विचारणे एतावत् पर्यन्तं मया यद् निरूपितं विचारयन्तु भवन्तः। मध्ये कदापि शिष्य उवाच इति नागतम्। अयं श्लोकः अस्ति 13+200 द्विशततमः 13+200 अयं श्लोकः वर्तते। मध्ये कदापि अस्माभिः शिष्य उवाच इति न ज्ञातम्। अत्र आगतम्। अर्थात् एतावत् कालपर्यन्तं यदुक्तं तत्र भवता सम्यक् प्रकारेण विचारः कृतः अस्ति। अन्ततो गत्वा अत्र विचारणायाः विचारस्य प्रश्नस्य आवश्यकतायां सत्याम् एव त्वया प्रश्नः उपस्थापितः वर्तते इति कृत्वा त्वं निपुणः अस्ति। एतावत् कालपर्यन्तं मया यदुक्तं तत्सर्वं महत्वपूर्णं तु आसीदेव, किन्तु तत्र प्रश्नः न समुत्पन्नः। अत्र प्रश्नः समुत्पन्नः। भगवत्पादाः कथयन्ति इयं भूमिः एव प्रश्नभूमिः अस्ति। अस्यां चर्चायां प्रश्नस्य आवश्यकता एव आसीत् त्वया तस्मिन् समये अयं प्रश्नः पृष्टः इति कृत्वा विचारणे त्वं निपुणः। मध्ये मध्ये कदाचित् कश्चित् समर्थः गुरुः तादृशमेव वदति। कीदृशं वदति? यद् अत्र कश्चित् छात्रः किमपि पृच्छेत् इति भावनया एव वदति। वर्तमानकाले तु छात्राः तेषु स्थानेषु अपि न पृच्छन्ति। कारणं ते प्रबुद्धाः सन्ति, जानन्ति। किन्तु अत्र भगवत्पादाः कथयन्ति विचारणे त्वं निपुणः असि। यद् योग्ये स्थाने त्वया सत्यम् उक्तम्। अत्र कश्चिदेकः समर्थः शिष्यः वदति
अहमादि विकारास्ते तदभावोऽयमप्यनु। हे विद्वन् त्वया यदुक्तं तदुचितम् उक्तम्। विचारकरणे त्वं निपुणः असि, अर्थात विचारं कर्तुं समर्थः असि। एवं च सुसूक्ष्मया बुद्ध्या विद्धि। इदानीम् अहम् एतस्य प्रश्नस्य यत् समाधानं ददामि तत् समाधानं त्वया सुसूक्ष्मया बुद्ध्या श्रोतव्यमस्ति। एतस्य एकः अर्थः भवति, एका सूक्ष्मा बुद्धिः भवति। सूक्ष्मा बुद्धिः यस्याः सम्पर्कः वर्तते आत्मना सह। ऋतुम्भरा प्रज्ञा वा प्रज्ञा शब्दः प्रयुक्तः वर्तते। केवलं बुद्धिः शब्दः अत्र न योजनीयः। भवतु अत्र सुसूक्ष्मया बुद्ध्या इत्यत्र बुद्धि शब्दस्य तृतीया एकवचनं वर्तते, किन्तु सुसूक्ष्मया इति यद् बुद्ध्याः विशेषणम् अस्ति तद् विशेषणं विशिष्टं वर्तते बुद्ध्याः। व्यावहारिकी बुद्धिः या भवति, चर्चायां या बुद्धिः भवति, तर्के या बुद्धिः भवति, इयं बुद्धिः भिन्ना अस्ति। तया सुसूक्ष्मया बुद्ध्या इदानीं त्वया एतस्मिन् विषये किमपि श्रोतव्यमस्ति, ज्ञेयमस्ति। कारणम् अयम् आत्मा ज्ञाता अस्ति। अयम् आत्मा ज्ञाता अस्ति। एवं च अहम् इति अहङ्कारः वर्तते। एतस्य अहङ्कारस्यापि सः ज्ञाता अस्ति, किन्तु सुषुप्त्यावस्थायाम् अभावः भवति। कस्य? अहङ्कारस्य, विकारस्य। मनुष्यः यदा स्वपिति सुप्तः भवति तस्मिन् समये तस्य अहङ्कारः अपि सुप्तः भवति। अहङ्कारः सुप्तः भवति नाम अन्तःकरणचतुष्टयं सुषुप्तं भवति। मनः स्वपिति पश्चात् सर्वेपि स्वपन्ति। कोलाहलः यः वर्तते स च कोलाहलः अस्ति मनसः। निद्रावस्थायां मनसः एव सत्ता नास्ति चेत् अन्येषां सत्तानां तु का स्थितिः? तद्वत् अत्र प्रोक्तमस्ति यत् सुषुप्त्यावस्थायाम् अहङ्कारस्यापि अभावः भवति। तस्मिन् समये यत् तत्त्वम् अवशिष्यते तत् तत्त्वं ज्ञेयमस्ति। तस्य तत्त्वस्य नाम अस्ति ज्ञाता। स जानाति। आत्मज्ञानं प्राप्तव्यमस्ति इति न, आत्मनः ज्ञानम् अस्ति एव, किन्तु निद्रावस्थायां यत् सुखम् अनुभूयते तत् सुखमेव जाग्रदावस्थायाम् अनुभूयते चेत् आत्मज्ञानं जातमिति वक्तुं शक्यते। नान्यथा आत्मा तु ज्ञानसम्पन्नः एव अस्ति। आत्मा ज्ञानं प्राप्नोति इति न, आत्मा जानाति इति जीवः यदा जानाति तदा आत्मज्ञानं जातमिति अस्माभिः स्वीकर्तव्यम्। तावत् कालपर्यन्तं जीवसंज्ञा अस्ति, किन्तु अयं जीवः यदा पूर्णतया वेत्ति, जानाति यद् मयि यद् आत्मतत्त्वम् अस्ति तस्मिन् आत्मतत्त्वे एव सर्वं निहितमस्ति इति यदा जीवः जानाति तदानीम् एतस्याः यात्रायाः प्रारम्भः जातः इति अस्माभिः स्वीकर्तव्यम्। तर्हि अत्र एकः भावः एकश्च अभावः वर्तते। आभ्यां द्वाभ्यां यद् ज्ञेयमस्ति तद् जगत् अस्ति, आत्मा नास्ति। भावेन अभावेन ज्ञातुं न शक्यते। एतादृशं तत्त्वम् आत्मतत्त्वम् अस्ति। भावेन अभावेन ज्ञातुं शक्यते, किन्तु जगत् न तु आत्मा। एतादृशः अयं महत्त्वपूर्णः विषयः वर्तते। गुरुणा समाधानं दीयते, किन्तु समर्थः कश्चित् गुरुः समाधानं ददाति चेत् तस्य सिद्धान्तः, तस्य दृष्टान्तः अपि तादृशः एव भवति यत्र अस्माभिः सावधानेन श्रोतव्यं भवति। अतः एतस्य महत्त्वपूर्णस्य विषयस्य पुनः चर्चां वयम् अग्रे कालक्रमेण विधास्यामः। अद्य समयावधि सञ्जातः इति कृत्वा अयं जनः अत्रैव विरमति द्वाभ्यां श्लोकाभ्याम्। धर्मस्य विजयो भूयाद् धर्मस्य पराभवः।
प्राणिनां चैव सद्भावः भूयाद्विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। ॐ